Swaha. Vaniji, you can put forth the question. Vaniji. पाठः अस्ति नमस्ते गुरुजी तेलुगु मध्ये प्रष्टुं शक्यते यदि संस्कृते कष्टम् इति चिन्तयति चेत्। యా ఓకే యా నాకు డౌట్ ఉందండి. నా డౌట్ ఏంటంటే ఇప్పుడు నిన్న మీరు ఒక ఎగ్జాంపుల్ ఇచ్చారు కదండి చెట్టుది. సో దట్ ఈస్ ఎనర్జీ కదండి యాక్చువల్లీ. ఆల్ ఆబ్జెక్ట్స్ హ్యావ్ ఎనర్జీ. ఆల్ ఆబ్జెక్ట్స్ హ్యావ్ లో ఎనర్జీ ఉంటుంది కదండి. సో దట్ హౌ వి సీ దెమ్ అని నేను అలా విన్నాను. సో సో హౌ టు negate the very existence of the tree and believe that it's a reflection. It's like reflection. అది నా డౌట్ అండి. ప్రతిబింబం ప్రతిబింబం. ప్రతిబింబం కథం భవతి ఇతి వా? యా ఎస్ అవును. ఆమ్ బింబం ప్రతిబింబం ప్రతిబింబస్య అన్యత్ వస్తు అపేక్షితం భవతి. యథా దర్పణః దర్పణः అస్తి చేదేవ ప్రతిబింబం భవతి. किन्तु दर्पणः कः इति अस्माकं प्रश्नः. दर्पण दृश्यमान नगरी तुल्यम् इति उक्तवान्. दर्पण दृश्यमान नगरी तुल्यं वस्तुतः अत्र दर्पणः नास्ति. यत् रिफ्लेक्षन् करोति साधनं तद् रिफ्लेक्षन् साधनं नास्ति. अत्र केवलम् उपमानम्. उदाहरणतया चंद्र इव मुखम् इति वदामः. चंद्रमुखम् इत्युक्ते चंद्रस्य बिंब मंडलाकार रूपं भवति. मुखं तथा मंडलाकारम् अस्ति चेत् मुखस्य शोभा न भवति. चंद्रस्य शोभा चंद्रे मुखमस्ति चेदपि शोभा न भवति. मुखं चंद्रवत् केवलं मंडलमस्ति चेदपि मुखस्य शोभा न भवति. अतः उपमानस्य उपमेयस्य च भेदः भवति. किन्तु समानलक्षणं भवति आह्लादकरत्वम्. एवमेव विश्वं दर्पण दृश्यमान नगरी तुल्यम्. दर्पण दृश्यमान प्रतिबिंबं न भवति विश्वम्. प्रतिबिंबं भिन्नं बिंबं भिन्नं भवति प्रतिबिंबे. किन्तु विश्वस्य स्वरूपं बिंबाद आगत प्रतिबिंबं न रिफ्लेक्टेड प्रतिबिंबं न भवति. किन्तु तत्समानम्. अतएव स्वप्नः अस्माकम् उपमानम्. स्वप्ने बिंब प्रतिबिंब भावः न भवति. भाव एव दृश्यते. भाव एव दृश्यते. भाव एव पृथक् रूपं प्राप्नोति, पृथक् शब्दं प्राप्नोति, पृथक् गन्धं प्राप्नोति. भाव एव. अतः
प्रतिबिंबस्य बिंबस्य च मध्ये दर्पणः अत्र नास्ति। किंतु दर्पण दृश्यमान नगरी तुल्यं प्रतिबिंबम इव वयं विश्वं पश्यामः। वस्तुतः प्रतिबिंबं न भवति। प्रतिबिंब सदृशं वयं पश्यामः। तुल्यम् इति पदेन पूर्ण साम्यं न भवति। प्रतिबिंबस्य विश्वस्य च पूर्णं साम्यं नास्ति। अन्तः यदस्ति बहिरिव उद्भूतं, किन्तु बहिर्न उद्भूतं, बहिर्नास्ति विश्वम्। अत्र किञ्चित् समयात् पूर्वं वाणी आर्या उक्तवती, तस्याः प्रश्नः कः इत्युक्ते अत्र यदि वृक्षः अस्ति चेत् वृक्षं वयं द्रष्टुं शक्नुमः, तं स्प्रष्टुं शक्नुमः, तस्याः छायायाः शीतलत्वं जानीमः, अनुभवामः, एवञ्च तस्य फलानि खादामः। तर्हि एषः वृक्षः बहिः कथं न अन्तः कथम्, अन्तः एव अस्ति इति कथं वक्तुं शक्नुमः इति प्रश्नः। तत्र एकमेव उदाहरणं स्वप्नः। स्वप्नं कथं वयं बहिरिव पश्यामो वा स्वप्नम् अन्तरिव पश्यामो वा? बहिरिव पश्यामः। बहिरेव पश्यामो वा बहिरिव पश्यामो वा? बहिरिव, बहिः एव पश्यामः। स्वप्ने बहिः एव अस्ति सर्वं। बहिः न पश्यामः, स्वप्नं बहिरिव पश्यामः। विश्वं बहिरेव पश्यामः इव भाति, किन्तु स्वप्ने यथा बहिरिव दृश्यते अंतर्गतं भावमेव बहिरिव पश्यामः। एवं जगदपि अंतर्गतमेव जगत् बहिरिव उद्भूतम्। अंतर्विद्यमानमेव जगत् बहिरिव पश्यामः। तस्य साक्षात् उदाहरणमस्ति स्वप्नभावः। स्वप्ने भाव एव भवति, स्वप्ने बहिः किमपि न भवति। किन्तु स्वप्न अनुभवः चलनचित्रं पश्यामः इव भवति। वयं द्रष्टा पृथक् भवति, दृश्यं पृथक् भवति। द्रष्टा दृश्यं केन भवति? दर्शनरूप क्रियया भवति। द्रष्टा दृश्यं दर्शनम् इति त्रयं भवति। एवं विश्वस्यापि त्रयं भवति। द्रष्टा दर्शनं दृश्यं। किन्तु वस्तुतः स्वप्ने द्रष्टृत्वं पृथक् अस्ति वा? दर्शनक्रिया पृथक् अस्ति वा? दृश्यं पृथक् अस्ति वा? नास्ति। तत् कदा ज्ञायते? स्वप्न समाप्तौ ज्ञायते। एवमेव विश्वस्य समाप्तौ ज्ञायते किमपि एतत् न पृथक् न इति। कदा ज्ञायते? इदानीं न ज्ञायते।
रसः वा गन्धः वा छाया वा वृक्षस्य छाया दृष्टा छाया द्वारा तापशान्तिः अभवत् कार्यकारणविचारः अभवत् वृक्षः अस्ति चेत् छाया भवति वृक्षः अस्ति चेत् फलं भवति वृक्षः अस्ति चेत् पत्रं भवति इति सर्वमपि वस्तुतः भाव एव रस इति भावः वा रसः पृथग् वा गन्ध इति भावः वा गन्धः पृथग् वा एवमेव वृक्ष इति भावः एव अस्ति वृक्षः नास्ति एवमेव विश्वमिति भावः अस्ति विश्वं नास्ति आसनाలు తీసుకోండి విశ్వమితి భావः अस्ति विश्वं नास्ति इति वयं विश्वसिमः अन्यदासनं विश्व इति भावः अस्ति विश्वं नास्ति रस इति भावः रसः नास्ति गन्ध इति भावः गन्धः नास्ति इति अवगतं वा वाणी आर्य भवति एव अवगतवती वा भवत् सन्देहः शान्तो वा मातुः सन्देहः Yeah, a little bit language barrier actually. There's a language barrier, but I'll do a little bit of self-study. धन्यवादः. किञ्चित् अन्वयं कृत्वा मदुक्तं विषयं वदतु वत्स आङ्ग्लभाषायां प्रयत्नः करोमि आचार्यः किम् उक्तवान् इति चेत् whatever we see, think, feel, taste, touch, etc. Just like how in the dream, the best example given is the dream. In the dream, we do not know, we feel that there is a separate drashta, the one who is seeing. There is a drishya, the thing that is being seen, and also the kriya of darshana, the kriya, the seeing itself happening. Not just seeing, tasting, touching, smelling, etc. All of it is happening in the dream. And we in the dream think that there is I, there is the world, I am looking at it, I am feeling it, I am doing all kinds of things in the world. Parantu, as soon as this person wakes up and he thinks back, was there really a second person there? Was there really anything that was being touched? Was there really anything that was being seen, etc.? It is very clear that there was no other person there. Everything was in the mind. There was only the bhava of touching, bhava of tasting, etc. that existed. And through that only we thought that the world exists in the dream. In the exact same way, when we wake up, when we are awake and we see all these things, we are able to touch them, taste them, etc. Actually, there is what we are experiencing is only the bhava, not the actual object itself. The object is, and in fact, the object does not really exist. Only the bhava exists. Iti bhavaha eva satyam tatra yaha bhavayati saha mithya अथवा सः नास्ति इति उक्तवान्. एवमेव खलु अवगतवती वा माता आम गुरुजी आम यस यस थैंक यू तुम धन्यवादः. इतोपि अन्ये प्रश्नाः सन्ति वा अद्य प्रश्नानेव कुर्मः श्वः पाठं पुनः पठामः यतः प्रतिदिनम् अस्माकम् अल्पः समयः किन्तु जिज्ञासवः भवन्तः सन्ति
किन्तु भवतां परीक्षाः अपि सन्ति। अधिककालं वयं न स्वीकुर्मः, अल्पकालं प्रतिदिनं किञ्चित् विनोद इव, वेदान्तविनोदः भवतां विविधकार्यक्षेत्रे विविधपरिश्रमकरणं कृत्वा परिशोधनं कृत्वा श्रान्ताः भवन्ति। तत्र वेदान्ततत्त्वं भवति किञ्चित् विनोदः, विनोदाय वेदान्तः। जीविते सर्वेषामपि विविधक्लेशाः भवन्ति, क्लेशानां सर्वेषामपि निवारणं कुत्र भवति? बहिर्न भवति। ज्वरः भवति, औषधं भवति, एवं श्रमः भवति, स्नानं भवति, स्नानेन श्रम शान्तिर्भवति, औषधेन रोगस्य शान्तिर्भवति। एवमेव विविधलौकिकव्यवहाराणां द्वारा यः श्रमरूपः, असहनरूपः, विविध उत्तरदायित्वरूपः यः क्लेशः भवति, तस्य क्लेशस्य निवारणं स्वस्वरूपचिन्तनं, स्वस्वरूपचिन्तनमेव वेदान्तः इति अनुद्यतां वत्स। एवं भवती अवगतवती वा? यदि नावगतवती तर्हि पुनः अनुवादः। सा एव न, सर्वे अन्येपि कदाचित् एवं द्वयमपि भवतु, कदाचित् अहमपि आङ्ग्लं शनैः ज्ञास्यामि। एवं so I am also like to discussion in English. एवं महोदय। Butler English now, my English. After I will a Butler English. किम् उक्तवान् इत्युक्ते we are exhausted by the world and our own lives. At the end of the day, every single day as we are going through our daily life, be it research or anything else, in order to get shamana, in order to get shanti, in order to get relaxation and peace from all the stresses and dissatisfactions that we carry, स्वस्वरूप चिन्तनमेव तस्य एकः औषधम् इति. So thinking about one's own nature is Vedanta, and doing it every day to some time, for a little bit of time, is a kind of vinoda and a kind of relaxation away from our daily lives. इति उक्तवान्। धन्यवादः। आचार्य महोदय, मह्यम् एकः प्रश्नः अस्ति। शृण्वन्ति वा महोदय? आचार्य शीघ्रम्, आर् यु एबल् टु हियर् मी? आमां श्रूयते महोदय, पृच्छतु पृच्छतु। महोदय, अतः सर्वमपि विश्वं बिम्बम् एव अस्ति, तदा आत्मः अथवा अहम् आत्मः सः एषः विश्वे
किमर्थं किमर्थं द्रष्टुमिच्छति एतत् सर्वं? किमर्थम् एतत् विश्वे सर्वाणि कार्याणि कर्तुमिच्छति? किमर्थम् एतत् प्रतिबिम्बं द्रष्टुमिच्छति आत्मन् इति मह्यं किञ्चित् सन्देहः अस्ति। अत्र एकमेव समाधानं विश्वं पृथक् नास्ति। एतत् करणमेव विश्वम्। आत्मा इत्युक्ते एतद् विश्वभिन्नं न। विश्वभिन्नं न इति कृत्वा आलोचनमपि विश्वम्, आत्मापि विश्वम्, क्रियापि विश्वम्, गुणः अपि विश्वम्, एकान्तता विश्वम्, अनेकान्तता विश्वम्, जगत् सर्वं विश्वम्, जगत् राहित्यमपि विश्वम्। जगदस्ति चेदेव जगत् राहित्यम् ऊहामहे, जगत् नास्ति चेत् जगत् राहित्यं न ऊहामहे। आत्मा अस्ति चेदेव आत्मा नास्तीति नास्तिकाः वदन्ति। आत्मा नास्ति तर्हि कथं नास्ति इति वदामः? अतः सर्वत्र अपि आत्मैव जगदिति वयं वदामः, जगदेव आत्मा इति वदामः। सृष्टिस्थितिलयाः एव आत्मा, आत्मा एव सृष्टिस्थितिलयाः। किमर्थमिति तत्र प्रश्नः नास्ति। नास्ति इति तु न वक्तव्यम्, अस्ति इति वक्तव्यम्। जगदस्ति इति कृत्वा आत्मा अस्ति, आत्मास्ति इति कृत्वा जगदस्ति। द्वयोर्भेदः कोऽपि नास्ति। यत्र भेदः भवति तत्र विश्वस्य प्रकटनं, यत्र भेदः न प्रकट्यते तत्र आत्मप्रकटनम्। एकमेव वस्तु पुरतः एकविधं दृश्यते, पृष्ठतः एकविधं दृश्यते। इदानीं हस्तः अस्ति, एवं दृश्यते, पृष्ठतः एवं दृश्यते। किन्तु अयं हस्त एव अयमपि हस्तः। एवमेव इदम् आत्मरूपम्, इदं विश्वरूपम्, अथवा इदमेव आत्मरूपम्, इदं विश्वरूपम्। भिन्नं नास्ति। एकं पश्यामः, एकं रूप्यकमिति वदामः, तत्र भावद्वयं भवति। प्रकटनार्थं भावद्वयम्, अनुभवार्थम् अभेदः। प्रकटनार्थं भेदः, यत्र प्रकटन आवश्यकता नास्ति तत्र अभेदः। एतं प्रश्नं भवान् जागृतावस्थायामेव पश्यति, पृच्छति। सुषुप्त्यावस्थायां भवान् न पृच्छति। किमर्थं न पृच्छति? पृच्छतु सुषुप्त्यावस्थायामपि न शक्यते। अतः सुषुप्ति अवस्था एकः भावः, स्वप्न अवस्था एकः भावः, जागृत अवस्थापि एकः भावः। अवगतं वा? परमाणुः भवन्तः परिशीलयन्ति, परमाणुः लघुः इति। लघु इति बृहद्दृष्ट्या लघु, लघुदृष्ट्या लघु अपि बृहत्। परमाणु अन्तः यदि विविध भावाः भवन्ति, विविध भेदाः सन्ति, परिशोधनेन ज्ञायन्ते, तर्हि परमाणुः कियान् विशालः।
इति ज्ञायते। अतः एतत् सर्वं विश्वं विशालं दृश्यते, किन्तु एतत् सर्वं परमाणुः इति एकक्षणं चिन्तयतु। अतः चिन्तनेन चिन्तनभेदेन अस्माकं व्यवस्था भिन्ना भवति। कर्ता इति प्रश्नः अत्रैव भवति। किमर्थं कर्ता इति प्रश्नः इत्युक्ते अस्माकं जीवानां कर्माणि। अत्र समाधानम् एतदेव वक्तव्यं। सः किमपि न करोति, अस्माकं कर्माणि तत्र कर्तव्यानि सन्ति इति कृत्वा अत्र समापयामः। श्वः पुनश्चिन्तयामः। अद्यैव समापनीयं नास्ति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति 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 इति धन्यवादः आचार्य। शान्तिं कृत्वा समापन कार्यं कृतवन्तः। किन्तु एषः समापन कार्यक्रमः न, आरम्भ कार्यक्रमः, चिन्तनस्य आरम्भ कार्यक्रमः। शुभं। धन्यवादाः, नमस्काराः। धन्यवादः। धन्यवादः। नमस्ते गुरुजी, नमस्ते।